पञ्चमः पाठः सूक्तिरत्नानि। आमुखम् सुष्ठुभाषितानि सुभाषितानि तानि आकर्षकाणि चिन्तोद्दीपकानि च भवन्ति। संस्कृतभाषायाम् अमूल्यानि सुभाषितानि सन्ति। नैके पण्डिताः सुभाषितान्यधिकृत्य बहुधा परामृष्टवन्तः। तेषु प्रमुखः भवति रवीन्द्रनाथ टागोर् महाशयः। तस्य मते सुभाषितानि विवेकगुलिकाः सन्ति। समाजस्य हिताय योग्यानि स्वातन्त्र्यादीनां पोषकरूपाणि कानिचन सुभाषितानि पठामः। तानि स्वजीवने स्वांशीकुर्मश्च। महाकविना कुमारनाशान् महोदयेन कैरळ्यां रचितं सुभाषितं संस्कृतभाषया अनूद्यते। स्वातन्त्र्यमेवाप्यमृतं स्वातन्त्र्यं चैव जीवितं पारतन्त्र्यं मानिनां तु मरणाच्च भयानकम्। पदच्छेदः एवाप्यमृतम् एव अधिकम् अपि अधिकम् अमृतं चैव च अधिकम् एव मरणाच्च मरणात् अधिकं च। विग्रहः स्वातन्त्र्यं स्वस्मिन् तन्त्रः स्वतन्त्रः तस्य भावः स्वातन्त्र्यम्। मानिनां प्रशस्तं मानम् अस्य अस्ति इति मानी। तेषाम् अन्वयः अर्थः स्वातन्त्र्यम् एव अपि स्वतन्त्रता एव अपि। अमृतं मृतिराहित्यं स्वातन्त्र्यम् एव स्वतन्त्रता एव। जीवितं च जीवनं च मानिनां तु अभिमानिनां तु पारतन्त्र्यं स्वतन्त्रतायाः अभावः। मरणात् च मृत्योरपि भयानकं भीतिजनकं भवति अस्ति। सारांशः स्वातन्त्र्यमेव अमरत्वं भवति। स्वातन्त्र्यमेव जीवनं भवति। पारतन्त्र्यं तु अभिमानिनां मृत्युम् अपेक्ष्य भयानकं भवति। स्वातन्त्र्यं विना जीवनं मरणमेव इति आशयः।